न्ये नमः सर्वगर्वविमर्जिन्ये नमः सर्वलोकप्रियाय नमः सर्वलोकप्रियाय नमः वान्ये नमः वान्ये सर्वविद्याधिदेवतायै नमः ॐ पार्वत्यै नमः ॐ देवमात्रे नमः ॐ देवमात्रे नमः मनीषाय नमः मनीषाय नमः ॐ विध्यवासिन्य नमः विध्यवासि तेजोभक्त्यै नमः ओं तेजोभक्त्यै नमः ॐ महामात्रे नमः ॐ महामात्रे नमः ॐ कोटिसूर्य समप्रभायै नमः ॐ कोटिसूर्य समप्रभाय नमः ॐ देवताय नमः ॐ देवताय नमः ॐ वन्धिरूपाय नमः ॐ बन्धिरूपाय नमः ॐ सरोजाय नमः ॐ सरोजाय नमः ॐ वर्णरूपिण्ये नमः ॐ वर्णरूपिण्यै नमः श्रयाय नमः ॐ गुणाश्रयाय नमः गुणमध्यायै नमः ॐ गुणमध्याय नमः गुणत्रय विवर्जिताय नमः ॐ गुणत्रय नमः ॐ कर्मज्ञानप्रदाय नमः ॐ कर्मज्ञानप्रदाय नमः ॐ कान्ताय नमः ॐ कान्ताय नमः सर्वसंहारकारिण्यै नमः िण्यै नमः धर्मज्ञानायज्ञानाय धर्मनिष्ठाय कर्मनिष्ठायै सर्वकर्मविवर्जिताय नमः धर्मनिष्ठायै नमः सर्वकर्मविवर्जितायै नमः सर्वकर्मविवर्जितायै नमः नमः सम्भरत्रये नमः ओम नाम सम्भरये नमः ओम काम क्रोध ववर्ज्यकाय नमः ओम काम क्रोध विभत्सदायै नमः शंकराय नमः ओम शंकराय नमः ओम शांभवे नमः ओम शांभ भगे नमः ओम शान्ताये नमः ओम शात्ताये नमः चंद्र सूर्य अग्नलोचनाये नमः ओम चंद्र सूर्य अग्नलोचनाये नमः सुदयाये नमः ओम सुजयाये नमः ओम जगभोमिष्ठाये नमः ओम जयभोमिष्ठाये नमः ओम जाम्भव्ये नमः ओम जाम्भव्ये नमः ओम जनपोजिताये नमः ओम जनपोजिताये नमः ओम शास्त्राये नमः ओम शास्त्राये नमः ओम शास्त्रमयाये नमः

्रामर्ये नमः कल्पाय नमः कृष्ण मङ्गलाय नमः ब्राह्मणे नमः राम्ये नमः नारायण्ये नमः नारायण्ये रौद्रे नमः रौद्र्ये नमः चन्द्रामृत परिव्रत ृताय ज्येषाए नम ज्येषाए नम इंदिराय नमः ओम इंदिराय नमः ओम महामाया नम महामा नमः ओम जगत्िण्य नम जगत्ष्यािण्ये नमः ओम ब्रह्मांड कोटि संस्थाए नम ब्रह्मांड कोटि संस्थाए नमः ओम गा नमः